अब कसले जल दिने हातमा? ओम केशवाय नमः, ओम माधवाय नमः, ओम गोविंदाय नमः, ओम ऋषिकेशाय नमः। अब सबलाई थाल्ने। अब हल्ला। सबलाई थाल्ने। ल, अब यज्ञोपवीत धारणं गर्ने। अब यज्ञोपवीतं परमं पवित्रं प्रजापतिर्यत्सदां पुरस्तात् आयुष्यमग्र्यं प्रतिमुन्दशु। यहाँ हात। यज्ञोपवीतं बलमस्तु तेज। परमं पवित्रं प्रजापतिर्यत्सदां पुरस्तात् आयुष्यमग्र्यं प्रतिमुन्दशुभ्रं यज्ञोपवीतं बलमस्तु तेज। ल, पवित्रीकरण। अब हातमा जल दिने, बायाँ हातमा। बायाँ हातमा। ल, दायाँ हातले पवित्रीकरण। ओम अपवित्रः पवित्रो वा सर्वावस्थां वा स्मरेत् पुण्डरीकाक्ष बाह्याभ्यन्तरशुचि। ओम पुण्डरीकाक्ष पुनातो, पुण्डरीकाक्ष पुनातो। पृथ्वीमा एक हात जल। पृथ्वी मात्र मेरु शशि सुतलं छन्द कुम्भो देवता पवित्र करणे विनियोग। ल, भूमिको प्रार्थना। ओम पृथिवी त्वया दत्ता लोका देवी त्वं विष्णुना संसारे मां देवी पवित्रं पुरुषा। एकपटक हजुरले शिखामा हात लगाइदिने। ओम चिद्रूपिणी महामाये दिव्य तेज समन्विते तिष्ठ देवी शिखामध्ये तेजो वृद्धि कुरुष्व मे। ल, ओम।